ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयोर्भूतिर्ध्रुवाणी धर्मतिर्मम। स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजं नित्यं व्रजामि शरणं हरिं। सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलं येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः। लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। यस्य द्विरदवक्त्राद्याः पारिषद्याः परः विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। श्रौतस्मार्तात्मिकं कर्म निखिलं येन सूत्रितं तस्मै समस्तवेदार्थविदे विखनसे नमः। सूत्राणामन्यक्लप्तानां नेत्रं यच्च स्थिरीकृतं सूत्रं वैखानसं वन्दे भगवत्कर्मसूचकं। नारायणः पिता यस्य माता चापि हरिप्रिया भृग्वादिमुनयः शिष्या तस्मै श्रीविखनसे नमः। श्रीलक्ष्मीनारायणाभ्यां नमः। श्रीमते विखनसे नमः। भृगुमरीचित्रिकश्यपेभ्यो नमः। ॐ नमः सदसे नमः सदसस्पतये नमः सखीनां पुरोगानां चक्षुषे नमो दिवे नमः पृथिव्यै। सप्रदसभां मे गोपाय ये च सभ्याः सभासदः तानिन्द्रियावतः कुरु। सर्वमायुरुपासता। सर्वेभ्यः श्रीमहाभागवतजनेभ्यो नमः। ॐ ॐ ॐ। भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवदानुगृहीतो भगवदानुध्यातो भगवन्ध्यात्वा भगवत्कर्म करिष्यामि तद्भगवाननुमन्यताम्। अपक्रामन्तु भूतानि पिशाचाः प्रेतगुह्यकाः ये चात्र निवसन्त्येते देवता भुवि सन्ततम्। अपसर्पन्तु ये भूता भुवि संस्थिताः ये भूता विघ्नकर्तारस्ते गच्छन्त्वाग्नया हरेः। आसनमन्त्रस्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः श्रीकूर्मो देवता आसने विनियोगः। पृथ्वीत्वजा धृता लोका देवी त्वं विष्णुना धृता पञ्चदारय मां देवि पवित्रं गुरुशासनम्। अशेषजगदाधारमनन्तं कूर्मरूपिणम् आसनस्य विशुद्ध्यर्थमात्मानं तं भजे हरिम्। अं अनन्तासनाय नमः। यं योगासनाय नमः। विं विमलासनाय नमः। रं कूर्मासनाय नमः। इति भूशुद्धिं कृत्वा आचम्य हस्तो प्रक्षाल्य ऋग्वेदः प्रीणातु यजुर्वेदः प्रीणातु सामवेदः प्रीणातु अथर्ववेदः प्रीणातु इतिहासवेदः प्रीणातु चन्द्रमाः प्रीणातु महेश्वरः प्रीणातु आदित्यः प्रीणातु सोमः प्रीणातु दिशः प्रीणन्तु दिशः प्रीणन्तु वायुः प्रीणातु वायुः प्रीणातु इन्द्रः प्रीणातु इन्द्रः प्रीणातु विष्णुः प्रीणातु अग्निः प्रीणातु। हरये श्रीकृष्णाय नमः। इदं ब्रह्म पुनीमहे ब्रह्म पुनातु। प्राणानायम्य ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। गोमा भोज्योतिरसोऽमृतं ब्रह्म भूर्भुवः सुवरोम्। शुभाभ्यां शुभे शोभने अभ्युदयमुहूर्ते श्रीमहाविष्णुवराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीवेङ्कटाचलादि उत्तरप्रदेशे कृष्णा गोदावर्योर्मध्यदेशे भगवदालये भगवद्भागवत आचार्याणां सन्निधौ अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन प्रभवादिषष्टिसंवत्सराणां मध्ये श्रीक्रोधिनामसंवत्सरे दक्षिणायने वर्षऋतु भाद्रपदमासे शुक्लपक्षे प्रतिपद्यितौ सौम्यवासरे उत्तरानक्षत्रे शुभयोगशुभकर्ण एवं गुणविशेषणविशिष्टायाम् अस्यां शुभदितौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियः पदेः पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूसमेत श्रीवेङ्कटेश्वरस्वामिनः मुद्दिश्य देवताप्रीत्यर्थं स्वामिने नमः। शान्तिकल्याणमहोत्सवाख्ये कर्मणि आदौ निर्विघ्नेन परिसमावाप्त्यर्थं विश्वक्सेन आराधनं करिष्ये। ध्यानं विश्वक्सेनं सकलविबुधप्रौढसैन्याधिनादं मुद्राचक्रे करतलयुगे शङ्खदण्डौ ददानं मेघश्यामं सुफणिमुकुटं पीतवस्त्रं शुभाङ्गं ध्यायेत्येवं विजदतनुजं सूत्रवत्या समेतम्। विश्वक्सेनमशेषनिच्चरमहासेनाधिनादं चतुर्बाहुं शङ्खसुदर्शने च ददतं शक्तिं च दण्डं करैः श्यामं रत्नकिरीटकुण्डलधरं पीताम्बरालङ्कृतं वन्दे सूत्रवती जया सहचरं वैवस्वदाशामुखम्। वोमाग्नेयो यस्माद्यजामहे त्वा विश्वे सदा त्वं महितोऽनुशम्भो वैराजन्ते सुहृदन्निधत्तां प्रैषामधीशो विबुधानामनादिः यामे सस्तां धनितां दधातु। आर्यादु भगवान् दिव्यो दान्तस्यान्तो जनप्रियः परिशिष्टः सर्वभक्तानां सर्वदा धनतो वरः पुरुषः सगणः सूत्रवती जया सहायोजितः परं सह देवताभिरनुमन्यतां यस्तु धर्मरथो नित्यमृषिभिश्चानुगामिनं शान्तं भगवन्तं ॐ विश्वक्सेनमावाहयामि। ॐ शान्तमावाहयामि। ॐ हरमावाहयामि। ॐ अमितमावाहयामि। ॐ नित्यानपायिनमावाहयामि। तद्दक्षिणे सूत्रवतीमावाहयामि। वामे जयामावाहयामि। इति कूर्चेति समावाक्या पञ्चोपचारमन्त्रैः आसनं परिकल्प्य ॐ लं हं यं रं मं सूत्रवती जया सहित श्रीविश्वक्सेनाय नमः। पुष्पेण आसनं परिकल्पयामि। प्रैषामधीशो विबुधानामनादिः यामे शस्तां धनितां दधातु। सूत्रवती जया सहित श्रीविश्वक्सेनाय नमः। प्रणामं समर्पयामि। प्रार्थनां समर्पयामि। आग्नेयो यस्माद्यजामहे त्वा विश्वे सदा त्वं महितोऽनुशम्भो वैराजन्ते सुहृदन्निधत्तां सूत्रवती जया सहित श्रीविश्वक्सेनाय नमः। शुद्धोदकेन स्नापयामि। प्लोतेन विमृजामि। तद्बीजं तस्य हृदये सन्न्यस्य ॐ विं ॐ सूं ॐ जं अप्सरस्सुजो गन्धो गन्धर्वेषु च यत्यजः दैवो यो मानुषो गन्धः समागन्धः सुरभिर्जुषतां सूत्रवती जया सहित श्रीविश्वक्सेनाय नमः। गन्धं समर्पयामि। तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ विश्वक्सेनाय नमः। ॐ शान्ताय नमः। ॐ हराय नमः। ॐ अमिताय नमः। ॐ नित्यानपायिने नमः। ॐ सूत्रवत्यै नमः। ॐ जयायै नमः। सूत्रवती जया सहित श्रीविश्वक्सेनाय नमः। नानाविधपरिमलपत्रपुष्पाक्षतपूजानि समर्पयामि। अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुकृतम्। सूत्रवती जया सहित श्री विश्वक्सेनाय नमः। धूपमाघ्रापयामि। अहमस्मि प्रथमजा रथस्य पूर्वं देवेभ्यो अमृतस्य नाभिः यो मा दधाति सै देवमावाह। सूत्रवती जया सहित श्री विश्वक्सेनाय नमः। दीपं दर्शयामि। अर्घ्यं समर्पयामि। आचमनीयं समर्पयामि। अग्नाजाहि वेतजे गृणानो हव्यदातजे निहोता सत्सि बर्हिषि। ॐ नमो नारायणाय। सूत्रवती जया सहित श्री विश्वक्सेनाय नमः। फलोपहारं निवेदयामि। एते शतं वरुणजे सहस्रं यज्ञियाः पाशा वितताः पुरुत्रा तेभ्यो न इन्द्रः सवितोद विष्णुर्विश्वे देवा मुञ्चन्तु मरुतः स्वस्या। सूत्रवती जया सहित श्री विश्वक्सेनाय नमः। पानीयं समर्पयामि। आचमनीयं समर्पयामि। घृतात्परिमण्डजिवाप्सु स्नेहः सर्वाधिकः सर्वधत्तेषु सर्वः सचेतनश्चेतयते सुशक्त्या एको लोकान् गर्भवत्पादु सर्वान्। सूत्रवती जया सहित श्री विश्वक्सेनाय नमः। सदक्षिणाकं ताम्बूलं समर्पयामि। विश्वक्सेनाय विद्महे वेत्रहस्ताय धीमहि तन्नः शान्तः प्रचोदयात्। सूत्रवती जया सहित श्री विश्वक्सेनाय नमः। मन्त्रपुष्पं समर्पयामि। सुरासुरशिरोरत्नमरीचिखचिताङ्घ्रये विघ्नान्धकारसूर्याय विश्वक्सेनाय ते नमः। विश्वक्सेन हरेर्भक्तपूजायां हीनमेव यत् तत्क्षमस्वेति वक्ष्यामि प्रणामं स्वीकुरु प्रभो। मन्त्रहीनं क्रियाहीनं भक्तिहीनं च मोपते यत्पूजितं मया देव परिपूर्णं तदस्तु ते। अनजाध्यान आवाहनादि त्रयोदशोपचारपूजया भगवान् श्री विश्वक्सेनः सुप्रीतः सुप्रसन्नो वरदो भवतु। यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः। सूत्रवती जया सहित श्री विश्वक्सेनं यथासुखं यथास्थानं प्रतिष्ठापयामि। शोभनार्धं क्षेमाय पुनरागमनाय च उत्तरे शुभकर्मण्यविघ्नमस्तु।